शंकर पूजिते शारदे तीरगे शृङ्गेर्याख्यपुरस्थिते सुविमले सन्मौनि संसेविते श्रीमच्छङ्करदेशिकेन्द्ररचिते तुङ्गापगातीरगे शृङ्गेर्याख्यपुरस्थिते सुविमले सन्मौनि संसेविते शिवतमोरसस्तस्य भाजयते हनः सतेरिव मातरः तस्मा अरङ्गमामभोजस्य क्षयाय जिन्मथा आपो जनयथा जनः धिक्रावण्णो अकारशञ्जिष्णोरश्वस्य वाजिनः सुरभिनो मुखाकरत्प्रण आयोगुंसितारिषत् शुक्रमसि ज्योतिरसि तेजोऽसि देवो वस्सवितोत्पुनात्वच्छिद्रेण मधुवातारतायते मधुक्षरन्ति सिन्धवः माध्वेर्नः सन्तोषधेः वधुनक्तमुतोषसि मधुमत्पार्थिवगुं रजः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागुमस्तु सूर्यः माध्वेर्गावो भवन्तु नः जन्मने स्वादुरिन्द्राय स्ववेतु नाम्ने याः फलिनेर्याः फला पुष्पायाश्च पुष्पिणीः जातवेदसे सुनवाम सोममराते अतो निदहाति वेदः सनः परिषदति दुर्गाणि विश्वानावेव सिन्धुम् दुरितात्यग्ने तामग्निवर्णाम् तपसा ज्वलन्तीम् वैरोचनीम् कर्मफलेषु दुर्गाम् देवीकुम् शरणमहम् प्रपद्ये सुतरसितरसे नमः अग्ने त्वम् पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा ऊश्च पृथ्वी बहुलान उर्वे भवातोकायतनयाय शय्योः विश्वानि नो दुर्गः जातवेदस्सिन्धुन्ननावादुरितादिपर्षे अग्ने अत्रिवन्मनसा गृणानो अस्माकम् बोध्यविदातनोना कृतनादितकुम् सहमानमुग्रमग्निगुम् हुवेम दुर्गाणि विश्वाक्षामद्देवोऽतिदुरितात्यग्निः प्रत्नोषिकमेड्यो ध्वरेषु सनाच्च होदानव्यश्च सत्सि नागस्य पृष्ठमभिसंवसानो वैष्णवेन् लोकैहमादयन्ताम् कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गिः प्रचोदयात् हिरण्यवर्णाम् हरिणीम् सुवर्णरजतस्रजाम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनी यस्याम् हिरण्यम् विन्देयङ्गामश्वम् पुरुषानहम् अश्वपूर्वाम् रथमध्याम् हस्तिनादप्रबोधिनीम् श्रीर्मा देवी जुषताम् काम् सोऽस्मिताम् हिरण्यप्राकारामार्द्राम् ज्वलन्तीम् तृप्ताम् पद्मे स्थिताम् पद्मवर्णाम् तामिहोपह्वये श्रियम् चन्द्राम् प्रभासाम् यशसा ज्वलन्तीम् श्रियल्लोके ताम् पद्मिनीमीम् शरणमहम् प्रपद्ये लक्ष्मीर्मे नश्यताम् त्वाम् वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तमायान्तरायाश्च उपैतु माम् देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिम् ददातु मे क्षुत्पिपासामलाम् ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिम् च सर्वान् निर्नुद मे गृहात् गन्धद्वाराम् दुराधर्षान् नित्यपुष्टाङ्गरेषिणी ईश्वरीम् सर्वभूतानाम् तामिहोपह्वये श्रियम् मनसः काममाकोतिम् वाचः सत्यमशीमहि पशूनाम् रूपमन्नस्य मयि श्रीश्रयताम् यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियम् वासय मे कुले मातरम् पद्ममालिनीम् आर्द्राम् पुष्करिणीम् पुष्टिम् सुवर्णाम् हेममालिनीम् सूर्याम् हिरण्मयीम् लक्ष्मीम् जातवेदो आवह आर्द्रा यः कर्णेयष्टिम् पिङ्गलाम् पद्ममालिनीम्
चन्द्राभिरण्मयेन लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं प्रभो दङ्गावो दास्योश्वान् विन्देयम् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् देवस्य त्वा सवितुः प्रसवे अश्विनोर्बाहुभ्याम् पूष्णो हस्ताभ्याम् अश्विनोर्भैषज्येन तेजसे ब्रह्मवर्चसा याभिषिञ्चामि पूष्णो हस्ताभ्याम् सरस्वत्यै भैषज्येन वीर्यायान्नाद्यायाभिषिञ्चामि देवस्य त्वा सवितुः प्रसवे अश्विनोर्बाहुभ्याम् पूष्णो हस्ताभ्याम् इन्द्रस्येन्द्रियेण श्रिययशसे बलायाभिषिञ्चामि हर्यमणं बृहस्पतिमिन्द्रं दानाय चोदया आदित्यान् विष्णुं सूर्यं ब्रह्माणं च बृहस्पतिम् देवस्य त्वा सवितुः प्रसवेऽश्विनोर्बाहुभ्याम् पूष्णो हस्ताभ्यागुं सरस्वत्यै यन्त्रयन्त्रेणाग्नेस्त्वा साम्राज्येनाभिषिञ्चामि इन्द्रस्य बृहस्पते साम्राज्येनाभिषिञ्चामि देवी जुजुषाणा कृता च शक्मान्नो वाचमुशते शृणोतु जुष्टो वाचो भूया सञ्जुष्टो वाचस्पतये देवि वाक् यद्वाचो मधुमत्तस्मिन्माधा स्वाहा सरस्वत्यै रुचास्तोमगुं समर्थय गायत्रेण रथन्तरम् बृहद्गायत्र वर्तने तिस्रो देवेर्बर्हिरेदगुं सदन्विडा सरस्वती भारती महे गृणाना चोदयित्रे सोनृतानां चेतन्ते सुमतीनाम् यज्ञं दधे सरस्वती भावीरवे कन्या चित्रायुः सरस्वती वीरपत्नी धियं धात् ज्ञाभिरच्छिद्रगुं शरणगुं सजोषा दुराधृशं यज्ञन्नो देवीरमुते सुधत्ता पावमानेर्यो अध्येते ऋषिभिः संवृतगुं रसम् तस्मै सरस्वती दुहे क्षीरगुं सर्पिर्मधोदकम् पावकानः सरस्वती वाजेभिर्वाजिनीवते यज्ञं वष्टुधिया वसुः सरस्वत्यभिनोने शिवस्य मापस्परेः पयसामान आधक मात्वत्क्षेत्राण्यरणानि गन्मा उत नः प्रिया प्रियासो सप्तस्वसा सुजुष्टा सरस्वती स्तोम्याभूत् इमा जिह्वाना युष्मदा नमोभिः प्रतिस्तोमगुं सरस्वति जुषस्व तव शर्मन् प्रियतमे दधानाः उपस्थेयाम शरणन्न वृक्षम् देवीं वाचमजनयन्त देवाः तां विश्वरूपाः पशवो वदन्ति महाकारायै नमः महाङ्कुशायै नमः विनीतायै नमः विमलायै नमः विश्वायै नमः विद्युन्मालायै नमः विलासिन्यै नमः चण्डिकायै नमः चन्द्रवदनायै नमः चन्द्रलेखाविभूषितायै नमः सावित्र्यै नमः सुरसायै नमः दिव्यायै नमः दिव्यालङ्कृतिभूषितायै नमः वाग्देव्यै नमः वसुधायै नमः तीव्रायै नमः महाभोगायै नमः महाबलायै नमः गोदावर्यै नमः गोमत्यै नमः जटिलायै नमः प्रीतायै नमः सौदामिन्यै नमः भोक्तायै नमः सत्यवादिन्यै नमः सुधामूर्त्यै नमः सुभद्रायै नमः सुरवन्दितायै नमः सुप्रभायै नमः चित्रायै नमः दुर्गायै नमः त्रिविद्यै नमः त्रिकालज्ञायै नमः ब्रह्मिष्ठायै नमः त्रिगुणात्मिकायै नमः महाशान्त्यै नमः महाविद्याधारिण्यै नमः स्वरात्मिकायै नमः शास्त्ररूपायै नमः शुम्भासुरमर्दिन्यै नमः गर्जिन्हायै नमः रक्तबीजनिहन्त्र्यै नमः धूम्रलोचनदर्पघ्न्यै नमः निशुम्भप्राणहारिण्यै नमः चामुण्डायै नमः दण्डहन्त्र्यै नमः मुण्डकायप्रभेदिन्यै नमः शमस्तायै नमः ब्राह्म्यै नमः माहेश्वर्यै नमः कौमार्यै नमः वैष्णव्यै नमः वाराह्यै नमः इंद्राङ्ग्र्यै नमः चामुण्डायै नमः चित्राम्बरविभूषितायै नमः चित्रमालाधरायै नमः रूपकायै नमः वेपनायै नमः श्वेताननायै नमः नीलभुजायै नमः पीवरस्तनमण्डितायै नमः
सूक्ष्ममध्यायै नमः रक्तपादायै नमः नीलचङ्घिकायै नमः बुद्धिरूपायै नमः तुष्टिरूपायै नमः निद्रारूपायै नमः चतुराननजायायै नमः चतुर्वर्गफलप्रदायै नमः श्रीसरस्वत्यै नमः श्रीशारदा परमेश्वर्यै नमः एकेन चक्रमपरेण करेण शङ्खम् अन्येन सिन्धुतनयामवलम्ब्य तिष्ठन् वामेतरेण वरदाभयपद्मचिह्नम् लक्ष्मी नृसिंह मम देहि करावलम्बम् अन्धस्य मे हृतविवेकमहाधनस्य चोरैर्महाबलिभिरिन्द्रियनामधेयैः मोहान्धकारकुहरे विनिपातितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम् प्रह्लादनारदपराशरपुण्डरीक व्यासादिभागवतपुङ्गवहृन्निवास भक्तानुरक्तपरिपालनपारिजात लक्ष्मी नृसिंह मम देहि करावलम्बम् लक्ष्मी नृसिंह मम देहि करावलम्बम् लक्ष्मी नृसिंह चरणाब्जमधुव्रतेन स्तोत्रं कृतं शुभकरं भुवि शङ्करेण ये तत्पठन्ति मनुजा हरिभक्तियुक्ताः ते यान्ति तत्पदसरोजमखण्डरूपम् ते यान्ति तत्पदसरोजमखण्डरूपम् इति श्रीशङ्करभगवत्पूज्यपादविरचितं लक्ष्मीनृसिंहकरुणारसस्तोत्रम् यस्वसमेतते विश्वतः सोमवृष्ण्यम् भवावाजस्य सङ्गथे आप्यायस्वमदिन्तमसोम विश्वाभिरोतिभिः भवानः सप्रथस्तमः संतेपयागुंसि समयन्तु वाजाः संवृष्ण्यान्यभिमातिशाः आप्यायमानो अमृताय सोम दधिक्रावण्णो अकारसञ्जिष्णोरश्वस्य वादिनः सुरभिनो मुखाकरत्प्रण आयोगुंशतारिशत् आदधिक्राशवसा पञ्चकृष्णे सौर्यैव ज्योतिषापस्तदान सहस्रसा शतसा वाद्यर्वा प्रणक्तुमध्वासमिमावचागुंसि शुक्रमसि ज्योतिरसि तेजोऽसि देवो वत्सवितोत्पुना त्वच्छिद्रेण मधुवातारतायते मधुक्षरन्ति सिन्धवः माध्वेर्नः सन्त्वोषधेः मधुनक्तमतोषसि मधुमत्पार्थिवगुंरजः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागुम् अस्तु सौर्यः माध्वेर्गावो भवन्तु नः सानः शिवाः शर्कराः सन्तु सर्वाः अग्नेरेतश्चन्द्रगुं हिरण्यम् अतिप्रयच्छन्दुरिचिन्तरेयम् याः फलिनेर्या अफला पुष्पायाश्च पुष्पिणे बृहस्पतिप्रसूतास्तानो मुञ्चन्तगुंहसः अपैतमृत्युरमृतन्न आगन्वैव स्वतो नो अभयम् कृणोतो वर्णम् वनस्पतिर्वाभिनश्येयतागुम् रयस्य च तान्नश्यते सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् प्रभाविम् विश्वतो विश्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुषयेवेदकम् सर्वम् यद्भूतयस्य भव्यम् उदामृतत्वस्यैषानः इदन्नेनातिरोहति एतावानस्य महिमा अतोऽध्यायविश्वपूरुषः पादोऽस्य विश्वाभूतानि विपादस्यामृतम् दिवे विपादोर्धोदयपुरुषः पादोऽस्यः भवात् पुनः ततो विश्वम् व्यक्रामत वासनानुशने अभि तस्माद्विराडजायत विराजोऽधिपूरुषः प्रजातोऽत्यरिच्यत पश्चाद्भौमिमथो पुरः वसन्तो अस्यासीदाद्यम्
ग्रीष्मध्वश्चरद्धभिः सप्ताभ्यासन्दर्भयः त्रिसप्ततिः देवायज्ञन्दर्वाणाः अबद्धं पुरुषं वशं संयज्ञं बृहचित्रोक्षन् पुरुषं जातमग्रतः तेन देवायजन्ता साध्यार्षयस्तये यज्ञात् सर्वहुतः संभृतं वृषदाद्यं वशोगस्तागच्छग्रेवायव्यान् आरण्यान् ग्राम्यास्तये यज्ञात् सर्वहुतः तस्मादजायत तस्मादश्वाजायन्त एकेजो भयादतः रामोहयज्ञरे तस्माज्जाताजावयः यत्पुरुषं यदथः यथा व्यकल्पयन् मुखं दिमस्य को बाहो आवोपादां चेते ब्राह्मणो आसेदन्तरिक्षं शीर्ष्णोद्योस्तमनर्तता तभ्यां भोमर्तिसहस्रोत्रात् तथा लोकागम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्यधीरः दाता पुरस्ताद्यमुदागहार चक्रः प्रविद्वान् प्रतिशस्तिदस्रः तमेवं विद्वान् मुदयः भवति आन्यः पन्थायनाय विद्यते यज्ञमयजन्तदेवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानस्ततन्ते यत्तमोर्वे साध्यास्सन्ति देवाः अभ्यः सम्भोतः पृथिव्यैः स्वाश्च तस्य त्वष्टा विदधद्रोपमेते तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृतयः भवति आन्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते परीक्षीणां पदमिच्छन्ति वेधसः यो देवेभ्यः आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः ओर्षाय ब्राह्मये देवाग्रे तदब्रुवन् कस्मैवं ब्राह्मणो विद्यात् तस्य देवा सन्वशे एष्यते लक्ष्मीश्चपत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तं यो रावृणीमहे आतुयज्ञाय दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजं सन्नो अस्तु द्विपदे सञ्जदुष्पदे ॐ शान्तिः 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 सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वन्नारायणं देवमक्षरं परमं पदं विश्वतः परमान् नित्यं विश्वन्नारायणगुं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वरगुं शाश्वतगुं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्म तत्त्वन्नारायणः परः यच्चकिञ्चिज्जगत्सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेन्दं विश्वशम्भुवं पद्मकोशप्रदेकाशगुं हृदयं चाप्यधोमुखम् अधोनिष्ट्यावितस्यां तेनाभ्यामुपरितिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततगुं शिलाभिस्तुलम्बत्याकोशसन्निभम् तस्यां ते सुशिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतोमुखः संतापयति स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखाणीयोर्ध्वा
नीलतोयतमध्यस्थात् विद्युल्लेखेव भास्वरा निवारशोकवत्तन्वी पीताभास्वत्रणोपमा तस्याः शिखाया मध्ये परमात्मा स ब्रह्म स शिवः स हरिस्सेन्द्रः सोऽक्षरः परमस्वरो अतो देवा अवन्तु नो यतो विष्णुर्विचक्रमे पृथिव्याः सप्तधामभिः इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पांसुरे त्रीणि पदा विचक्रमे विष्णुर्गोपादाभ्या अतो धर्माणि धारयन् विष्णोः कर्माणि पश्यत यतो व्रतानि इन्द्रस्य युज्यः सखा तद्विष्णोः परमं पदं सदा पश्यन्ति दिवेव चक्षुरा ततम् विष्णोर्यत्परमं पदम् वज्रनखाय विद्महे तीक्ष्णदग्गुष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् ॐ देवस्य त्वा सवितुः प्रसवे अश्विनोर्बाहुभ्याम् ओष्णो हस्ताभ्याम् अश्विनोर्भैषज्येन तेजसे ब्रह्मवर्चसा याभिषिञ्चामि देवस्य त्वा सवितुः प्रसवे अश्विनोर्बाहुभ्याम् ओष्णो हस्ताभ्याम् सरो हस्ताभ्यागुं सरस्वत्यै वाचो यन्तुर्यन्त्रेणाग्ने बृहस्पते स्वा साम्राज्येनाभिषिञ्चामि दक्षय्योरावृणेमहे यज्ञाय स्वस्तिर्मानुषेभ्यः प्राज्ञाय नमः चण्डकोपिने नमः सदाशिवाय नमः हिरण्यकशिपुध्वंसिने नमः दैत्यदानवभञ्जनाय नमः गुणभद्राय नमः महाभद्राय नमः बलभद्राय नमः सुभद्रकाय नमः करालाय नमः विकरालाय नमः विकर्त्रे नमः सर्वकर्तृकाय नमः शिंशुमाराय नमः त्रिलोकात्मने नमः ईशाय नमः सर्वेश्वराय नमः विभवे नमः भैरवाडम्बराय नमः दिव्याय नमः अच्युताय नमः कवये माधवाय नमः अधोक्षजाय नमः अक्षराय नमः शर्वाय नमः वनमालिने नमः वरप्रदाय नमः विश्वम्भराय नमः अद्भुताय नमः भव्याय नमः श्रीविष्णवे नमः पुरुषोत्तमाय नमः अनघास्त्राय नमः नखास्त्राय नमः सूर्यज्योतिषे नमः सुरेश्वराय नमः सहस्रबाहवे नमः सर्वज्ञाय नमः सर्वसिद्धिप्रदायकाय नमः वज्रदंष्ट्राय नमः वज्रनखाय नमः महानंदाय नमः परंतपाय नमः सर्वमंत्रैकरूपाय नमः सर्वयंत्रविदारणाय नमः सर्वतंत्रात्मकाय नमः अव्यक्ताय नमः सुव्यक्ताय नमः भक्तवत्सलाय नमः वैशाखशुक्लभूतोत्थाय नमः शरणागतवत्सलाय नमः उदारकीर्तये